मरतरूपाणि चतुशतसहस्रशः इति कनिष्ठपौषः नानाभिधनिर्वाणि नानावर्णाकृतिनी च इति करतलपृष्ठभस्त्रायोः अङ्गन्यः नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः इति हृदयाय नमः न चैनं क्लेदयन्तापो न शुष्यति मारुतः इति शिरसे शाः अच्छिद्दोऽयमोदच्च अयम् अक्लद्दो अशुष्र एव च इति शिखाय एव षट् नित्य सर्वगतस्थानुर् अचलयं सनातन इति कवचायोः पुष्य मे परतरूपाणि शतशतसहस्रशः इति नेत्रत्रयोः नानाभिधनि दीपानि नानावर्णाकृतिनी च इति करतलपृष्ठभागस्त्रायोः ध्यानम् ॐ पट्टाय प्रतिमुदितं भगवतानारायणं व्यासं ग्रथितं पुराणं मुनिनामुक्ते महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं शास्त्रदायिनीं ॐ तामृतसंवाहामि भगवद्गीते भगवद्गीते वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं विश्वगुरुतथा जगद्गुरुला मन्दारनीलोत्पला शैलग्राहपतिकृपेण मोहनीकर्णेन बेलाकोला अश्वत्थामो विकर्ण घोरमुखरा दुर्योधनायावर्तिनी सुत्तीर्णा कल्पन्नवै ननात्यागोपकेशरं हरिकथा